नमस्कार। संस्कृत भाषा शिक्षण में आप सब लोगों का हार्दिक स्वागत। पूर्व पाठ में हम प्रयोगों के बारे में जानकारी प्राप्त कर रहे थे। आइए इस पाठ में उसी विषय का अनुवर्तन करेंगे। नमो नमः। नमो नमः। संस्कृत भाषा शिक्षणे भवतां हार्दं स्वागतम्। वयं पूर्वतनपाठे कर्मणि प्रयोगस्य अभ्यासं कुर्वन्तः आस्म। कर्मणि प्रयोगे कर्तृवाचकः तृतीयान्तः भवति इत्यपि ज्ञातवन्तः। इदानीं तमेव अंशं पुनः स्मरामः। अहं कर्तरि प्रयोगे वाक्यं वदामि, भवन्तः कर्मणि प्रयोगे तस्य परिवर्तनं कृत्वा वदन्तु। कुम्भकारः करोति। कुम्भकारेण क्रियते। शिशुः क्रीडति। शिशुना क्रीड्यते। कविः लिखति। कविना लिख्यते। बालः पठति। बालेन पठ्यते। सेवकः गच्छति। सेवकेन गम्यते। नायकः पठति। नायकेन पठ्यते। लेखकः शृणोति। लेखकेन श्रूयते। वृद्धः चलति। वृद्धेन चल्यते। सेविका प्रक्षालयति। सेविकया प्रक्षाल्यते। महिला पचति। महिलया पच्यते। अहं लिखामि। मया लिख्यते। त्वं पृच्छसि। त्वया पृच्छ्यते। कर्मणि प्रयोग में कर्तृ शब्द हमेशा तृतीया विभक्ति में होते हैं। अभी तक जो आपने वाक्य देखे हैं उनमें तो कर्तृ शब्द तृतीया विभक्ति एक वचन में थे। परिशीलयन्तु। वृद्धेन, महिलया, सेविकया, मया इत्येवं प्रकारेण कर्तृवाचक शब्दः एकवचनान्तः एव अस्ति। अत्र सर्वत्र द्विवचनान्तः बहुवचनान्तः अपि भवितुम् अर्हति। यथा पुत्राभ्यां चल्यते, सेवकाभ्यां क्रियते, महिलाभ्यां पच्यते, आवाभ्यां पृच्छ्यते। कर्तृवाचक शब्दः बहुवचनान्तः चेत् एवं भवन्ति। यथा आरक्षकैः गम्यते, सेवकैः पृच्छ्यते, अस्माभिः श्रूयते, महिलाभिः पृच्छ्यते। अनेनैव प्रकारेण अभ्यासं कुर्मः। अहम् एकं क्रियापदं लिखामि। भवन्तः द्विवचनान्तं कर्तृपदं योजयित्वा वाक्यानि वदन्तु। यथा क्रीड्यते, शिशुभ्यां क्रीड्यते। इदानीं भवन्तः वदन्तु। भवती वदतु। भवद्भ्यां क्रीड्यते। महिलाभ्यां क्रीड्यते। मूर्खाभ्यां क्रीड्यते। समीचीनम्। पशुपालाभ्यां क्रीड्यते। आवाभ्यां क्रीड्यते। साधनाभ्यां क्रीड्यते। युवकाभ्यां क्रीड्यते। मार्जालाभ्यां क्रीड्यते। मित्राभ्यां क्रीड्यते। क्रीडालुभ्यां क्रीड्यते। हस्तिभ्यां क्रीड्यते। छात्राभ्यां क्रीड्यते। इदानीम् अहम् अन्यत् क्रियापदं लिखामि। बहुवचनान्तं कर्तृपदं योजयित्वा भवन्तः वाक्यानि वदन्तु।
दृश्यते यथा सेवकैः दृश्यते, मातृभिः दृश्यते, युष्माभिः दृश्यते, कर्मकरैः दृश्यते। भवान् आरम्भं करोतु। चित्रकारैः दृश्यते। सर्वैः दृश्यते। कैः दृश्यते? भवतीभिः दृश्यते। अन्धैः न दृश्यते। आरक्षकैः दृश्यते। शिक्षकैः दृश्यते। अस्माभिः दृश्यते। वैद्यैः दृश्यते। मर्कटैः दृश्यते। विज्ञानिभिः दृश्यते। एतैः दृश्यते। समीचीनम्। अभी तक आपने जो अभ्यास देखे वो बहुवचन में थे। इसका अर्थ यह हुआ कि कर्मणि प्रयोग में कर्तृ शब्द का वचन जो भी हो उससे क्रियापद का संबंध नहीं होता है। मानिए इदानीम् उक्तेषु सर्वेषु वाक्येषु क्रियापदम् एकवचनान्तम् एव अस्ति। तर्हि अन्यवचनयोः प्रयोगः कथम्? हाँ, तद् ज्ञातव्यं चेत् कर्मपदव्यवस्था ज्ञातव्या। बोधयिष्यामि। अत्र वाक्यद्वयम् अस्ति। सेवकः जलं नयति, सेवकेन जलं नीयते। प्रथमवाक्ये अपि जलम् अस्ति, द्वितीयवाक्ये अपि जलम् इति अस्ति। उभयत्रापि रूपं समानम् अस्ति। जलम् इति द्वितीया विभक्त्यन्तं रूपम् अस्ति। अत्र प्रथमा विभक्त्यन्तं रूपम् अस्ति। तन्नाम कर्मणि प्रयोगे कर्मपदं सर्वदा अपि प्रथमा विभक्त्यन्तमेव भवति। यथा रामेण पुस्तकं पठ्यते, धनिकेन धनं दीयते, सेविकया वस्त्रं प्रक्षाल्यते, तया मधुरं खाद्यते, बालेन दुग्धं पीयते। अब आपने जान लिया होगा कि कर्मणि प्रयोग में कर्मवाचक पद प्रथमा विभक्ति में होता है। कर्मवाचक शब्द यदि नपुंसक लिंग का हो तो कर्तरी प्रयोग में और कर्मणि प्रयोग में उसका रूप समान होता है। इदानीम् एतादृशानि वाक्यानि भवन्तः वदन्तु। भवती वदतु। मया गानं गीयते। शुक्लेन फलं खाद्यते। तेन धनं दीयते। समीचीनम्। मया पुस्तकं पठ्यते। मार्जालेन दुग्धं पीयते। शिष्येन वाक्यम् उच्यते। मया मुखं प्रक्षाल्यते। मया वाक्यं श्रूयते। मया मुखं मार्ज्यते। समीचीनम्। मया गृहं निर्मीयते। महिमया वस्त्रं क्रीयते। मया उपनेत्रं ध्रियते। उत्तमम्। एतेषु सर्वेषु वाक्येषु कर्मपदं नपुंसकलिङ्गम् आसीत्। यदि पुल्लिङ्गं भवति तर्हि रूपं भिन्नं भिन्नं भवति। तद् इदानीं पश्यामः।
बालः श्लोकं पठति, बालेन श्लोकः पठ्यते। कर्तरिप्रयोगे श्लोकम् इति द्वितीयान्तम् अस्ति, कर्मणि प्रयोगे श्लोकः इति प्रथमान्तम् अस्ति। अत्र श्लोकं श्लोकः इति भिन्नं भिन्नं रूपम् अस्ति। यथा सः दीपं नयति, तेन दीपः नीयते। सः सुधाखण्डं क्रीणाति, तेन सुधाखण्डः क्रीयते। शिक्षकः छात्रं पाठयति, शिक्षकेन छात्रः पाठ्यते। इदानीं भवन्तः एतादृशानि वाक्यानि वदन्तु यत्र कर्मपदं पुल्लिङ्गं भवेत्। भवान् वदतु। सेवकेन भारः नीयते। अमरशकेन चोरः दण्ड्यते। नायकेन दण्डं नीयते। नायकेन दण्डः नीयते। नायकेन दण्डः नीयते। कुम्भकारेण घटः क्रियते। तेन इतिहासः पठ्यते। मया विदेशः गम्यते। ज्ञानेन्द्रेण वेदः ज्ञायते। बालेन शिलाखण्डः क्षिप्यते। त्वया विषयः श्रूयते। मया दर्पणः दृश्यते। आरक्षकेन चोरः निगृह्यते। व्याख्यात्रा पाठः क्रियते। इदानीं परिवर्तन अभ्यासं कुर्मः। अहं कर्तरिप्रयोगे वाक्यं वदामि, भवन्तः कर्मणि प्रयोगे तत् परिवर्त्य वदन्तु। अध्यापकः प्रश्नं पृच्छति। अध्यापकेन प्रश्नः पृच्छ्यते। सः मन्त्रं वदति। तेन मन्त्रः उच्यते। सः मन्त्रं शृणोति। तेन मन्त्रः श्रूयते। लेखकः काव्यं लिखति। लेखकेन काव्यं लिख्यते। शिशुः दुग्धं पिबति। शिशुना दुग्धं पीयते। महिला पाकं करोति। महिलया पाकः क्रियते। सः वाक्यं स्मरति। तेन वाक्यं स्मर्यते। छात्रः विद्यालयं गच्छति। छात्रेण विद्यालयः गम्यते। कर्मवाचक शब्द पुल्लिंग का हो तो कर्तरी प्रयोग और कर्मणि प्रयोग में अलग अलग ही रूप होते हैं। ऐसे कि कर्तरी प्रयोग में ग्रंथम और कर्मणि प्रयोग में ग्रंथः होते हैं। यदि कर्मपदं स्त्रीलिङ्गं भवति तर्हि कथं रूपं भवति इति पश्यामः। सः वार्तां जानाति। तेन वार्ता ज्ञायते। वार्ताम् इति प्रथमवाक्ये कर्मपदं द्वितीयान्तम् अस्ति। वार्ता इति द्वितीयवाक्ये प्रथमान्तम् अस्ति। एवं रूपे भेदः अस्ति। इदानीम् एतादृशानि वाक्यानि भवन्तः वदन्तु। मालाकारेण
माला रच्यते। मया देवी प्रणम्यते। तेन सखी सूच्यते। भवता निद्रा क्रियते। एतादृशानि वाक्यानि भवन्तः वदन्तु। भवान् वदतु। पितामह्य कक्षा गच्छते। वृद्धेन पत्रिका पठ्यते। तथाकारेण कथा लिख्यते। मन्त्रिणा सञ्चिका परिशील्यते। मया शाटिका क्रीड्यते। रामेण नगरी गम्यते। चोरेण पेटिका उद्घाट्यते। नाविकेन नदी तीर्यते। छात्रेण पाठशाला गम्यते। लतया माला रच्यते। तेन लेखनी स्वीक्रियते। समीचीनम्। कर्मवाचक शब्द स्त्रीलिंग का हो तो कर्तरी प्रयोग और कर्मणि प्रयोग में भी अलग अलग ही रूप होते हैं। जैसे कर्तरी प्रयोग में पत्रिकाम और कर्मणि प्रयोग में पत्रिका ऐसे होता है। एतावता वयं त्रिषु लिङ्गेषु कर्मपदस्य एकवचनस्य प्रयोगं ज्ञातवन्तः। इतः परम् अग्रिमेषु पाठेषु अन्यवचनयोः प्रयोगं ज्ञास्यामः। वयमिदानीम् एकं सुभाषितं शृणुमः। युक्तियुक्तं वचोग्राह्यं बालादपि शुकादपि। युक्तियुक्तं वचोग्राह्यं बालादपि शुकादपि। अयुक्तं नैव च ग्राह्यम् अयुक्तं नैव च ग्राह्यम् साक्षादपि बृहस्पतेः साक्षादपि बृहस्पतेः। युक्तियुक्तं वचोग्राह्यं बालादपि शुकादपि। अयुक्तं नैव च ग्राह्यं साक्षादपि बृहस्पतेः साक्षादपि बृहस्पतेः। श्रुतस्य सुभाषितस्य तात्पर्यम् एवमस्ति। युक्तियुक्तं वचनं सर्वदा स्वीकरणीयम्। तादृशस्य वचनस्य कथयिता बालः वा कुतो न स्यात्। तिर्यक् जन्तुः शुकः वा कुतो न स्यात्। तथापि तादृशं वाक्यं स्वीकरणीयमेव। अयुक्तं वाक्यं देवगुरुः बृहस्पतिः साक्षात् वदति चेदपि तद् न स्वीकरणीयम्। यतः अयुक्तम् इत्यतः तद् स्वीकर्तुं योग्यं न भवति। यतः तादृशस्य वाक्यस्य कथयिता कः इति अस्माभिः न चिन्तनीयम्। युक्तं किम् अयुक्तं किम् इति विचारः करणीयः। स्वीकर्तुं योग्यं चेत् तद अवश्यम स्वीकरणीय। सुभाषित का अर्थ, हमें सर्वदा युक्ति युक्त वचन ही स्वीकार करने चाहिए, चाहे वो वचन कोई छोटा बालक बोले, चाहे कोई शुकादी पक्षी ही क्यों ना बोले। किंतु हमें कदापि अनुपयुक्त वचन ग्रहण नहीं करना चाहिए, चाहे वो वचन देवगुरु बृहस्पति के ही क्यों ना हो। इसका अर्थ यह हुआ कि कौन बोलता है इसकी अपेक्षा क्या बोलता है पर हमें ध्यान देना चाहिए। अहमिदानीम् एकां कथां वदामि। कश्चन साधुः आसीत्। सः प्रतिदिनं
समुद्रस्य तीरं गत्वा शिलायाम् उपविश्य ध्यानं करोति स्म। तत्रैव आत्मानन्दम् अनुभवति स्म। तस्य चिन्ताः सर्वाः दूरीकृताः अभवन्। आत्मानन्दम् अनुभवन् सर्वदा शान्तः सन् सः ध्यानं करोति स्म। सः एवं निश्चलम् उपविश्य ध्यानं करोति स्म। केचन पक्षिणः तत्समीपम् आगत्य क्रीडन्ति स्म। तस्य भुजयोः शिरसि उपविश्य निर्भीकतया क्रीडन्ति स्म। तथापि सः विचलितः न भवति स्म। कदाचित् कश्चन व्याधः साधुं दृष्टवान्। सः वस्तुतः पक्षिणः गृहीतुम् आगतवान् आसीत्, परन्तु एकः अपि पक्षी तस्य हस्तगतः न अभवत्। एतेन खिन्नः व्याधः साधुं पृष्टवान्, भोः साधो, भवत्समीपे एते पक्षिणः आगत्य निर्भीकतया क्रीडन्ति, किन्तु अहम् एकमपि पक्षिणं ग्रहीतुं न शक्नोमि। अतः कृपया भवान् श्वः एकं पक्षिणं गृहीत्वा मह्यं ददातु इति। साधुः व्याधस्य वचनम् अङ्गीकृतवान्। अनन्तरदिने समुद्रतीरं गत्वा ध्यानार्थम् उपविष्टवान्। अहो आश्चर्यम्! एकः अपि पक्षी साधु समीपं न आगच्छति एव। तस्य उपरि एव डयमानाः केचन पक्षिणः दूरं दूरम् एव गच्छन्ति, परन्तु साधोः समीपं न आगच्छन्ति एव। एतत् सर्वं साधुः लक्षितवान्। किमर्थं स्यात् इति चिन्तितवान्। साधुः ज्ञातवान् यत् यादृशी आलोचना भवति तादृशं फलं भवति। मम मनसि दुष्टा आलोचना आसीत्, अतः एव पक्षिणः मत्समीपं न आगताः एव। यादृशं चिन्तनं तादृशं फलम् इति। कथायाः अर्थः ज्ञातः खलु? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ यही समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।